श्री गणेशाय नमः अश्व श्री राम रक्षा स्तोत्र मंत्रस्य बुधकौशिका श्री देवता। सीता देवता अनुष्टुप छंदः सीता शक्तिः श्रीमद हनुमान कीलकम् श्री, की श्री रामचन्द्र प्रीत्यथेजपे विनियोगः मतध्यानम् अच्छा ध्याये दाजानुबाहुम् लक्ष धनुषम्बद्ध पद्मासनस्थम् पीतम् वासो वसानम् नवकमलदलस्परधिनेत्रम् प्रसन्नम् वामाङ्कारूढ सीता मुख कमल मण्डलम् रामचन्द्रम् चलितम् रघुनाथस्य शतकोटि प्रविस्तरम् एकैकमक्षरम् पुंसा महापातकनाशनम् ध्यात्वा लीलोत्पलः श्यामम् रामम् राजीवलोचनम् जानकी लक्ष्मणोपेतम् चटा सासीतूर्णधनुर्बाण पाणिम् रक्तम् चरान्तकम् स्वलीलया जगत् प्रातुर्माविर्भूतमजम् विभुम् राम रक्षाम् पठेत् प्राज्ञः पा अग्निम् सर्वकामदा शिरोवे राघव पातु दशरथात्मजः कौसल्येयोदृशो पातु विश्वामित्रप्रियश्रुती घ्राणम् पातुमखत्राता मुखम् सौमित्रवत्सलः जिह्वालिध्याली पातु कण्ठम् भरत वन्दितः स्कन्धो दिव्यायुधः पातु भुजो भग्नेश कार्मुकः करो सीतापति पातु हृदयम् जामदग्न्यजित मध्यम् पातु खल ध्वंसीनाभिम् जाम्बवदाश्रया सुग्रीवेशकटी पातु शक्तिनि हनुमत्प्रभु ऊरूरघुत्तमः पातु रक्ष कुलविनाश जानुनी सेतु पातु जङ्गे दशमुखान्तकः पादो विभीषण श्रीद पातु वा वपुः एताम् रामबलोपेताम् रक्षाय सुकृतिम् पठे। सिराय सुखी पुत्री विजयैर्वियी भवेत् पातालभूतलव्योमाचारिणः षद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षि तम् रामेति रामभदरेति रामचन्द्रे वा स्मरन् नरो न लिप्यते पापैर्भुक्तिम् मुक्तिम् च विन्दति जगज्जैकमन्त्रेण रामनाम्नाभिलक्षितम् यः कण्ठे धारये तस्य करस्ता सर्वसिद्धयः वज्रपञ्जरनामेदम् यो रामकवचम् स्मरेत् अव्यातान्य सर्वत्र लभते जय मङ्गलम् आरिष्ठवान् यथा स्वप्ने राम रक्षामि माम्भः तथा लिखितवान् प्रातः प्रबुद्धो बुध कौशिकः आराम कल्पवृक्षाणाम् भिराम श्रीलोकानाम् राम श्रीमान् सनप्रभो तरुणो रूप सम्पन्नो सुकुमारो महाबलो पुण्डलीक विशालाक्षो चीलकृष्णाञ्जिनाबरो फलमूलाशिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथ भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानाम् श्रेष्ठो सर्वधनुष्मताम् रक्षकुलनिहन्तारोत्रायेताम् नो रघुतमो आत सज्ज धनुषा रक्षणाय मम रामलक्ष्मणा रतपति सदैव गच्छताम् सन्नन्धः कवची खड्गी चापबाणधरो युवा गच्छन् न साकम् रामः पातु स लक्ष्मणः रामो नाशरती शूरो लक्ष्मणा न चरोवरी काकुष्ट पुरुष पूर्णः कौसलेयो लघुत्तमः वेदान्तवेद्यो यज्ञेश पुराण न पुरुषोत्तमः जानकी वल्लभः श्रीमान्न प्रमेय पराक्रमः जपे नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधालम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दुर्वादलश्यामम् पद्माक्षम् पीतवाससम् स्तुवन्ति नाभिर्दिवैर्न ते संसारिणो नरः रामम् लक्ष्मण रघुवरम् सीतापतिम् सुन्दरम् म् करुणार्णवम् गुणनिधि प्रप्रियं भारिकम् राजेन्द्रम् सत्यसन्धम् दशरथतनयम् श्यामलम् शान्तमूर्तिम् वन्दे लोकाभिरामम् रघुलतिलकम् राघवम् रावनारिम् रामाय राम भद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकर्कश राम राम श्रीराम राम शरणम् भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृहामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणम् प्रभवे माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे राम दयालुः नान्यम् जानेनैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा उरुतो माल्तिर्यस्य तम् वन्दे रघुनन्दनम् लोकाभिरामम् रणरङ्गधीरम् राजीवनेत्रम् सर्ववंशनाथम् कारुण्यरूपम् करुणाकरन्तम् श्रीरामचन्द्रम् शरणम् प्रपद्ये मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजम् वा नरयूतमुख्यम् श्रीरामदूतम् शरणम् प्रबध्ये कूजन्तम् राम मधुरम् मधुराक्षरम् पारुय्यविता शाका वन्दे वाल्लीति कोकिलम् आपदामपहरतारम् भार्तारम् सर्वसम्प्रदा लोकाभिरामम् श्रीरामम् भूयो भूयो न माम्यहम् भरजनम् भवबीजानाम् अर्जनम् सुख सम्प्रदा तर्जनम् यमदूतानाम् रामरामीति गर्जनम् रामो राज्यमणिः सदा विजयते रामम् रमेशम् भजे रामेणायता निशाचदशम् रामाय तस्मै नमः रामान् नास्ति परायणम् परतरम् रामस्य दासोऽहम् रामे चित्तलयः सदा भवतु मे भो रामामुद्धर राम रामेति रामेति रमे रामे, रामे मनोरमे सहस्रनाम ल राम नाम वरानये इति श्रीबुध कौशिक विरचितम् श्रीराम रक्षास्तोत्रसम् सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमसु जय रघुवीर समर्थ